श्री गुरुभ्यो नमः। वंदे वेदांत देशिकं श्री हयग्रीवस्तुतौ एकत्रिंशत्तम श्लोकः। पूर्वश्लोके स्वस्य अकिंचनत्वं अगतिकत्वं अनन्यशरणत्वं उल्लिख्य प्रकृतश्लोके तावत् श्री हयग्रीवस्य अनुग्रहं प्रार्थयति कविः। तत्प्रसादवशात् किम् अपेक्षते इत्यपि प्रस्तावयति। विद्याधिदेवः श्री हयग्रीवः तस्मात् प्रसादरूपेण ज्ञानमेव प्रार्थनीयम्। तद्वस्तु यथा वर्तते तस्य तद्रूपकं ज्ञानमेव अत्र विवक्षितं। तादृश ज्ञानप्राप्तौ अवरोधाः भवन्ति, संशयाः विपर्ययाः इत्यादयोपि भवन्ति। संशयो नाम अस्पष्टता, विपर्ययः नाम विपर्ययो मिथ्याज्ञानमतद्रूपप्रतिष्ठम् इति योगसूत्रम्। अपि च चित् अचित् ईश्वर इति तत्त्वत्रयस्य ज्ञानं परमोत्कृष्टम्। अस्य ज्ञानस्य अनध्ययनवशाद्वा मिथ्याज्ञानवशाद्वा बहवः पण्डिताः अपि विभ्रमन्ति अत्र। ते तत्त्वज्ञानविरुद्धं सिद्धान्तं कुतन्त्रैः निरूपयन्तः लोके प्रचारं कुर्वन्ति। तत्तादृशान् वादेषु निगृहीतुं तत्त्वानां संस्थापनार्थं भगवतः अनुग्रहं प्रार्थयति कविरत्र श्लोकानुसन्धानम्। अकम्पनीयान्यपनीतिभेदैः अलङ्कृषीरं हृदयं मदीयं शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चितव प्रसादात्। श्लोकान्वयः इत्थं तव प्रसादात् अपनीतिभेदैः अकम्पनीयानि शङ्काकलङ्क अपगम उज्ज्वलानि संयञ्चि तत्त्वानि मदीयं हृदयम् अलङ्कृशीरन्। अत्यन्तं सरलः श्लोकोऽयं। तव प्रसादात् तव अनुग्रहबलात् अपनीतिभेदैः नानाविधन्यायाभासैः कुतन्त्रैः अकम्पनीयानि विचाल्यानि दृढानि इत्यर्थः। शङ्काकलङ्क अपगम उज्ज्वलानि, शङ्का संशयादि अत्र अज्ञानविपर्यय अर्थात् मिथ्याज्ञानमपि अत्र अन्तर्भवति। कलङ्कः कल्मषम्, अपगमः निरसनं निष्कासनं, उज्ज्वलानि प्रकाशमाणानि, शङ्का एव कलङ्कः। शङ्काकलङ्कः तस्य अपगमनेन निष्कासनेन निरसनेन उज्ज्वलानि प्रकाशमाणानि संयञ्चि तत्त्वानि उत्तमानि समीचीनानि तत्त्वानि मदीयं हृदयं मम मानसम् अलङ्कृशीरन् अलङ्कुर्वन्तु आभूषयन्तु। तव प्रसादात् सर्वतत्त्वसाक्षात्कारो भवतु इति फलितार्थो भवति। तात्पर्यं तावत् तत्तादृशानि समीचीनानि तत्त्वानि, अत्र तत्त्वशब्देन चित् अचित् ईश्वर इति तत्त्वत्रयं ग्राह्यं, मदीयं हृदयमलङ्कुर्वन्तु अर्थात् मच्चित्तम् आविष्कुर्वन्तु। कीदृशानि इमानि तत्त्वानि? मिथ्यावादिनां सिद्धान्तस्य अपप्रचारिणां कुतन्त्रैः अविचाल्यानि अज्ञानशङ्काविपर्ययादि कल्मषरहितानि, येभ्यः अर्थात् शङ्कादि कल्मषानि येभ्यः अपगतानि तस्मात् प्रकाशमाणानि तादृशानि समीचीनानि तत्त्वानि मम मनसि आविष्कुर्वन्तु, मदीयं हृदयम् अलङ्कुर्वन्तु इति अस्य श्लोकस्य सारः। अग्रिमः श्लोकः अग्रिमे भागे चर्च्यते। निगमान्तमहादेशिकाय नमः। अकम्पनीयान्यपनीतिभेदैः अलङ्कृशीरं हृदयं मदीयम् शङ्काकलङ्कापगमोज्ज्वलानि तत्त्वानि संयञ्चितव प्रसादात्।